ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परमात्मने नमः। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद गीता श्रीमद्भगवद गीता अथ अथ तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः कर्मयोगः। Very good. Now we are practicing chapter 3, third verse. Shri Bhagavanuvacha श्रीभगवानुवाच Shri Bhagavanuvacha श्रीभगवानुवाच Bhagavan to bha, you can give more stress. Okay. Shri Bhagavanuvacha. Repeat after me 3 times. Everything. Okay. श्रीभगवानुवाच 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 If you can try, no, little more bha. Can you say bha? श्रीभगवानुवाच Shri Bhagavanuvacha to everyone. Shri Bhagavanuvacha. Can you say? श्रीभगवानुवाच Okay. Try. Okay. Lokesmin. लोकेऽस्मिन् लोकेऽस्मिन् विविधा निष्ठा लोकेऽस्मिन् विविधा निष्ठा लोकेऽस्मिन् विविधा निष्ठा 3 times. लोकेऽस्मिन् विविधा निष्ठा लोकेऽस्मिन् विविधा निष्ठा लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता पुरा प्रोक्ता पुरा प्रोक्ता मया नघ पुरा प्रोक्ता मया नघ पुरा प्रोक्ता मया नघ पुरा प्रोक्ता मया नघ पुरा मया प्रो नघ पुरा प्रोक्ता मया नघ लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ 3 times. लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन ज्ञानयोगेन साङ्ख्यानाम् ज्ञानयोगेन साङ्ख्यानाम् 3 times. ज्ञानयोगेन साङ्ख्यानाम् ज्ञानयोगेन साङ्ख्यानाम् ज्ञानयोगेन साङ्ख्यानाम् ज्ञानयोगेन साङ्ख्यानाम् ज्ञानयोगेन साङ्ख्यानाम् ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम् कर्मयोगेन योगिनाम् कर्मयोगेन योगिनाम् कर्मयोगेन योगिनाम् ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम् 3 times. ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम् ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम् Now we will say from right beginning.
श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानाम् ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम् कर्मयोगेन योगिनाम् Okay. Okay. हरि ओम् Can you tell another 2 times? यस् मैम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् श्रीभगवानुवाच Now, Likhita, thank you, Harshindra. Likhita, Yes, ma'am. once you please tell, no, I will tell and you repeat after me. Shri Bhagavanuvacha श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानाम् ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् कर्मयोगेन योगिनाम् Now you repeat another 2 times. Yes, ma'am. Just say on your own, like Shri Bhagavanuvacha. श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् Very good. Well, enough, okay? So, Hari Om Tat Sat.